महापुरुषस्य सद्गुरोः लक्षणानि शास्त्रे अभिहितानि। मातृतः पितृतः शुद्धभावो जितेन्द्रियः, सर्वागमानां सारज्ञः, सर्वशास्त्रार्थतत्त्ववित्, परोपकारनिरतः, जपपूजादितत्परः, अमोघवचनः शान्तः, वेदवेदाङ्गपारगः, योगमार्गानुसन्धायी, देवताहृदयङ्गमः इत्यादिगुणसम्पन्नः गुरुरागमसम्मतः इति। तत्र सद्गुरोः प्रथमं लक्षणमुक्तं मातृतः पितृतः शुद्धः इति। इत्युक्ते सत्कुलप्रसूतः इति अस्य वचनस्य अर्थः। इतः 70 वर्षेभ्यः प्राक् आन्ध्रदेशे मचिलीपट्टणाख्ये नगरे श्रीमन्तः तङ्गिराल वेङ्कटेश्वर अवधानी नामानः विप्रवर्याः आसन्। ते बाल्ये एव कृष्णयजुर्वेदं सम्पूर्णतया अधीत्य तदनन्तरं सदाचारसम्पन्नाः भूत्वा गृहस्थाश्रमं प्रविश्य स्वाश्रमोचितधर्मान् सम्यक्तया अनुतिष्ठन्तः भगवदनुग्रहलब्धवस्तुनैव अत्यन्तं सन्तुष्टाः, सत्त्वगुणसम्पन्नाः, सर्वेषामपि जनानाम् आदरपात्राणि बभूवुः।